नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम्।